अस्यां वर्तमानायां शुभदिनो अस्य श्रीमन्महादेवदेवेश्वरस्यां नमः स्वामी देवता मुद्दिश्य प्रीत्यर्थं पूर्वसंकल्पित प्रकारेण स्वस्ति श्री विश्वावसुनाम संवत्सरे दक्षिणायने वर्षऋतौ शुक्लपक्षे पौर्णमास्य वीर्यजत्राः स्थिरैरङ्गैः स्पष्टवागं तस्तनोभिः विषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तं सुजगं शमयतु द्यौः शान्ता सादित्येन शान्ता सा मे शान्ता सुजगं शमयतु पृथिवी शान्तिरन्तरिक्षगं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरादिशा शान्ति अग्निः शान्तिर्वायुः शान्तिः आदित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः